श्रीवेङ्कटेशस्तोत्रम् व्यंकर्णेश वेङ्कटेशो वासुदेव प्रद्युम्नो मृतविक्रमः सङ्कर्षणो निरुद्ध शेषादीपतिरेव च जनार्दनाः पद्मनाभो वेङ्कटाचलवासनाः श्रीकर्ता जगन्नाथो माधवो भक्तवत्सलाः गोविन्दो गोपति कृष्ण केशवो गरुडध्वजाः वराहो वामनश्चैव नारायण अधोक्षजाः श्रीहराः सर्वदेवो स्तुतो हरिः सूत्राकार पुरातनाः रमानाथो मही भरता भूधर पुरुषो तमाहा चोलपुत्र प्रिय शांतो ब्रह्मादिनं वर प्रधा श्रीनिधि सर्वभूतानां भयकृत भयनाशनाहा श्रीरामो राम भद्रशच भव बंधै भूतावासो गिरावास श्रीनिवास श्रियः पतिः अच्युतानन्दगोविन्दो गोविन्दो विश्वङ्कटनायकाः सर्वदेवैकशरणम् सर्वदेवैकरैपतम् समस्तदेवकवचम् सर्वदेवशिखामणिः कीर्तितमं किर्तितं यस्य विष्णु रमित तेजसाः त्रिकाल्ये यः पठे नित्यम् पापं तस्य न विद्यते राजद्वारे पठे भूवे সংগ্রামে विपु संकटे भूतसर्प पिषाच्छ आदि भयम् नास्ति कदाचन निर्धनो धनवान् भवेत् रोगातो रोगात् बद्धो मुच्येत बन्धनात् यदयति लोके तत्तत् प्राप्नोत्य संशयाः ऐश्वर्याजसन्मानन् भुक्ति भुक्ति परप्रदम् विष्णुर्लोकैकसोपानम् सर्वदुःखैक नाशनं सर्वैश्वर्यप्रदं सर्वमङ्गलकारकं मायाविपरमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय तै नमः ब्रह्माण्डपुराणे ब्रह्म नारदसंवादे श्रीवेङ्कटेशस्तोत्रम् सम्पूर्णम् श्रीकृष्णार् प्रणवसु शुभं भवतु हरि ओ